ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अनुग्रहेण अद्य पुनरेकवारम् अस्माभिः चैत्रमासे शुक्लपक्षे चतुर्थ्यां भौमवासरे एतदनुसारम् एप्रिल् मासस्य प्रथमदिनाङ्के 25 वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं विभोः मङ्गलं कामयन् अयं जनः मंगलाचरणपूर्वकं विवेकचूडामणिं प्रविशति। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः ध्यानसाधना प्रकरणे कथयन्ति यत् कस्य ब्रह्मतत्त्वस्य वा कीदृशस्य ब्रह्मतत्त्वस्य अहर्निशम् अस्माभिः चिन्तनं कर्तव्यं तस्मिन् सन्दर्भे इयं चर्चा वर्तते। अत्र यस्य श्लोकस्य अवगाहनं क्रियते सः श्लोकः अस्ति अस्तभेदमनपास्तलक्षणं निस्तरंगजलराशि निश्चलं नित्यमुक्तमविभक्तमूर्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि। अयं श्लोकः किं सूचयति? वस्तुतः अत्र चर्चा वर्तते ब्रह्मतत्त्वस्य, वस्तुतः अत्र चर्चा वर्तते आत्मतत्त्वस्य, वस्तुतः चर्चा वर्तते अस्माकं लक्ष्यस्य, अस्माकं ध्येयस्य, अस्माकं स्वरूपस्य, अस्माकं कार्यस्य। कर्तव्यकर्म किम् अस्माकं तदत्र
ब्रह्मतत्त्वमसि भावयात्मनि इति ध्रुवपङ्क्त्या भगवत्पादाः कथयन्ति। आदौ विविधेषु चरणेषु कीदृशं ब्रह्मतत्त्वं तद्वैशिष्ट्यं ते प्रतिपादयन्ति। पश्चात् कथयन्ति यत् कीटभ्रमरन्यायेन त्वया एतदेव कर्तव्यं वर्तते। महापुरुषाणाम् अनुभवः भवति, महापुरुषाणाम् अनुभूतिः भवति। अतः ते कथयन्ति यत् ब्रह्मतत्त्वम् एतादृशम् एतादृशम् अस्ति। अतः एतादृशस्य ब्रह्मतत्त्वस्य त्वयापि आत्मनि अनुभवः कर्तव्यः। अत्र एका उत्तमा कल्पना प्रदत्ता वर्तते। या कल्पना एकवारम् अस्माभिरपि कर्तव्या। कल्पनायां बन्धनानि न भवन्ति। तर्हि सा कल्पना का वर्तते? तर्हि एतस्मिन् श्लोके द्वितीयं चरणं यदस्ति तस्मिन् चरणे एका कल्पना प्रदत्ता वर्तते। तस्याः कल्पनायाः आश्रयः कर्तव्यः। अत्र उक्तमस्ति निस्तरङ्गजलराशि निश्चलम्। अत्र जलराशि नाम समुद्रः। तर्हि यदा यदा अस्माभिः समुद्रस्य नामोच्चारणं क्रियते तदा तदा एकः विस्तृतः जलराशिः एवं च तस्मिन् जलराशौ तरङ्गाः, एतदेव चित्रम् अस्माकं मानसपटले आगच्छति। किन्तु अत्र भगवत्पादाः कथयन्ति समुद्रः अस्ति, किन्तु कीदृशः समुद्रः अस्ति? तर्हि उक्तं निस्तरङ्गः, अर्थात् तरङ्गरहितः। कीदृशी उत्तमा कल्पना प्रदत्ता वर्तते। समुद्रतटं गत्वा समुद्रस्याश्रयं कृत्वा अस्माभिः तत्र उपविश्य नेत्रे निमील्य शान्तेन मनसा उपविश्य इयं कल्पना कर्तव्या यत् मम पुरस्तात् समुद्रः अस्ति, किन्तु इदानीम् अयं समुद्रः निस्तरङ्गः जातः, अर्थात् एतस्मिन् समुद्रे तरङ्गाः न सन्ति, शान्तः समुद्रः अस्ति। तद्वत् अस्माकं शरीरे अपि एकः जलराशिः अस्ति, अर्थात् एकः समुद्रः अस्ति। नेत्रे निमील्य अस्माभिः उपविश्यते चेत् तदानीं ज्ञानं भवति यत् तत्र विविधविचाराणां तरङ्गाः सन्ति। पश्चात् अस्माभिः कल्पना कर्तव्या यद् मयि यः एकः विशिष्टः समुद्रः अस्ति तस्मिन् समुद्रेपि तरङ्गाः न सन्ति, निस्तरङ्गः अयं समुद्रः, अर्थात् निर्विचारात्मिका स्थितिः। एतादृशः भावः अत्र दर्शितः वर्तते। शास्त्रेषु तथा निगदितं वर्तते यदस्माकं शरीरेपि एकः समुद्रः अस्ति। मनुष्यः यदा रुदति तस्मिन् समये नेत्राभ्याम् अश्रूणि समायान्ति। अश्रूणां स्थितिः कीदृशी वर्तते? तर्हि अश्रूणि अपि क्षारपूर्णानि सन्ति, अर्थात् नेत्राभ्यां निःसृतं जलं क्षारयुक्तम् अस्ति, यथा समुद्रस्य जलं क्षारयुक्तं भवति। शास्त्रे तथा प्रोक्तमस्ति यद् मनुष्यः यदा तस्य मातुः गर्भात् जन्म भवति ततः आरभ्य यावत् मृत्युर्न भवति तावत् पर्यन्तं यदि सः रुदति चेत् पुनः एकस्य नूतनस्य समुद्रस्य निर्माणं भवति। अर्थात् एकम् इदमपि वैशिष्ट्यं वर्तते यदस्माकं नेत्रयोः अस्माकं शरीरे एकः समुद्रः अस्ति वा एकस्मिन् समुद्रे यावत् जलमस्ति तावत् जलम् अस्माकं नेत्रयोः वर्तते। तर्हि अत्र समुद्रस्यैव जलमस्ति तस्य प्रमाणद्वयं वर्तते। यथा समुद्रस्य जलं क्षारपूर्णमस्ति अस्माकं नेत्रयोः जलमस्ति तदपि क्षारपूर्णमस्ति। एकम्
द्वितीयं यदि क्षारपूर्णमस्ति चेत् समुद्रस्यैव जलं भवति। अन्येषु जलाशयेषु एतादृशं क्षारपूर्णं जलं न भवति। द्वितीयं यथा समुद्रे तरङ्गाः सन्ति तद्वद् अस्माकं मस्तिष्के विचाराणामपि विविधाः तरङ्गाः सन्ति। तर्हि अत्र भगवत्पादाः कथयन्ति तादृशस्य समुद्रस्य कल्पना कर्तव्या यस्मिन् समुद्रे तरङ्गाः न सन्ति। निस्तरङ्गजलराशि निश्चलम्। अत्र निश्चलं नाम शान्तं। कीदृशः समुद्रः? शान्तः समुद्रः। समुद्रः एवमेव शान्तः वर्तते, किन्तु अत्र तरङ्गाः अपि न सन्ति। तादृशः शान्तः समुद्रः। ये समुद्रतटे निवसन्ति ते साक्षात् समुद्रं गत्वा समुद्रं दृष्ट्वा इमां कल्पनां कर्तुं प्रभवन्ति। अस्माकं पार्श्वे समुद्रः वर्तते। उद्घाटितलोचनाभ्यां तरङ्गयुक्तस्य समुद्रस्य निदर्शनं कर्तुं शक्यते, किन्तु निमीलितलोचनाभ्यां निस्तरङ्गस्य समुद्रस्य कल्पनामपि कर्तुं शक्यते। ध्वनिः आगच्छति। यत् दूरेपि संगमं दृष्ट्वा श्रुत्वा वा सागरध्वनिं विलयं यान्ति पापौघ सिंहं दृष्ट्वा मृगा इव इति यथा उक्तं, यत् समुद्रस्य ध्वनेः अपि एका फलश्रुतिः अस्ति। समुद्रस्य ध्वनिः श्रूयते चेदपि कल्याणं भवति, किन्तु तस्मिन् समये नाम ध्यानावस्थायां समुद्रस्य ध्वनिः न श्रोतव्यः, अपितु समुद्रः निस्तरङ्गः अस्ति, तरङ्गरहितः अस्ति इति दर्शनं कृत्वा, भावनां कृत्वा, कल्पनां कृत्वा शान्तमनसः स्थितिः कीदृशी भवति तस्य अत्र एकः भावः निर्दिष्टः वर्तते। नित्यमुक्तमविभक्तमूर्ति यत्, एतस्मिन् विषये अपि इदं ब्रह्मतत्त्वं नित्यमुक्तमस्ति, युक्तं नास्ति, मुक्तमस्ति। अर्थात् बद्धं नास्ति, मुक्तमस्ति। श्रीमद्भागवत महापुराणस्य 11 स्कन्धस्य 11 अत्र स्मर्तव्यः। तत्र बद्धपुरुषाणां लक्षणानि, मुक्तपुरुषाणां लक्षणानि तत्र प्रदत्तानि सन्ति। तर्हि वयं बद्धाः वा वयं मुक्ताः? तर्हि मातुः गर्भे अस्माकं यावत् स्थितिः भवति तावद् वयं बद्धाः, किन्तु नालच्छेदः भवति। तया प्रक्रियया एव भगवान् कथयति यदिदानीं त्वं मुक्तः असि, इदानीं बन्धनं नास्ति। किन्तु संसारस्य इदं स्वरूपं वर्तते यत् मातुः गर्भात् जन्म सम्प्राप्य अपि नालच्छेदानन्तरम् अपि जीवः संसारे बद्धः अस्ति इति भावनया एव संपूर्णं जीवनं जीवति। वस्तुतः मनुष्यः मुक्तः अस्ति। बन्धनानि तेन स्वयम् उत्पादितानि सन्ति, परमात्मना प्रदत्तानि बन्धनानि न सन्ति। अस्माभिरेव निर्णयः क्रियते यद् अनेन सह मम ऋणानुबन्धः, अनेन सह मम एतस्य सम्बन्धस्य बन्धनमस्ति, अनेन सह मम अत्र मम मातृत्वेन बन्धनम्, अत्र पितृत्वेन बन्धनम्, अत्र भ्रातृत्वेन बन्धनम्, अत्र भगिन्या स्वरूपेण मम बन्धनं, भगिनीस्वरूपेण मम बन्धनम्, अत्र मातुलत्वेन, अत्र पितृव्ययत्वेन। तर्हि विविधानि सम्बन्धरूपाणि बन्धनानि अस्माभिः स्वयम् उत्पादितानि सन्ति। वस्तुतः एतस्य जीवस्य स्वभावः अस्ति नित्य शुद्ध बुद्ध मुक्तः। वयं सर्वेपि मुक्ताः, किन्तु आशापाशैः वयं बद्धाः। परमात्मा न कथयति अस्माभिरेव सम्बन्धाः सृज्यन्ते, पश्चात् तत्र बन्धनानि सन्ति इति अनुभवः क्रियते। अत्र भगवत्पादाः कथयन्ति तव स्वरूपं कीदृशं वर्तते। तर्हि नित्यमुक्त वयं सर्वेपि मुक्ताः। यथा पक्षिणः सन्ति, यथा पशवः सन्ति, ते सर्वेपि जीवन्ति, वयमपि जीवामः, किन्तु कदापि केनापि कुक्कुरेण तादृशम् उक्तं स्यात्
यद् इयं कुक्कुरी मम माता अस्ति, अयं कुक्कुरः मम पिता अस्ति, अयं कुक्कुरः मम पुत्रः अस्ति, एवं प्रकारेण तेषां बन्धनानि न सन्ति। मुक्तेः अनुभवं तु ते प्रकुर्वन्ति, किन्तु अस्माभिः एका व्यवस्था निर्मिता वर्तते इति कृत्वा, नान्यथा स्वयं भगवत्पादाः कथयन्ति, कस्त्वं कोऽहं कुत आयातः का मे जननी को मे तातः का तव माता कः तव पिता। अत्र अनेन श्लोकेन तदेव स्पष्टं भवति यत् त्वं मुक्तः असि। मातुः गर्भात् नालच्छेदानन्तरं तव मुक्तिः त्वया स्वीकर्तव्या भवति, तस्याः मुक्तेः अनुभवः कर्तव्यः इति कृत्वा ब्रह्मतत्त्वं यथा मुक्तमस्ति, यथा देवक्याः गर्भात् भगवान् श्रीकृष्णः अवतरितः मुक्तः अस्ति इति कृत्वा साक्षात् ततः जन्माद्यस्य यतः निर्गतः, तद्वत् किन्तु मायायाः आवरणं साक्षात् तस्मिन् समये आगच्छति। अस्माभिः विचार्यते, ओहो अनया मात्रा जन्म प्रदत्तं, किमर्थम् एतस्याः त्यागः कर्तव्यः, कया रीत्या त्यागं कर्तुं शक्यते, कया रीत्या इतः गन्तुं शक्यते। अतः सर्वाण्यपि बन्धनानि अस्माभिः स्वीक्रियन्ते। तर्हि एतानि बन्धनानि अस्माभिः स्वीकृतानि सन्ति, वस्तुतः एतानि बन्धनानि न सन्ति, वयं मुक्ताः, तर्हि तस्याः मुक्तेः अनुभवः कर्तव्यः। तर्हि एवं प्रकारेण ब्रह्मतत्त्वमसि भावयात्मनि। अतः बुद्ध्याः मनसा वा स्वीकृतानि इमानि बन्धनानि सन्ति। तत्र कारणरूपा बुद्धिः वर्तते वा तत्र कारणरूपं मनः अस्ति। आत्मा न कथयति यद् इदं बन्धनं त्वया स्वीकर्तव्यम्। यः मुक्तः भवति सः अन्यान् अपि मुक्तं करोति वा मुक्तेः अनुभवं कारयति। आत्मा मुक्तः अस्ति, अतः मुक्त्याः अनुभवः तत्र भवितुमर्हति। बुद्धिः बद्धः अस्ति इति कृत्वा बन्धनस्य अनुभवं कारयति। मनः अपि कुत्रचित् बद्धम् अस्ति इति कृत्वा तन्मनः अपि बन्धनस्य अनुभूतिं कारयति। किन्तु भगवत्पादाः कथयन्ति, त्वं न मनः त्वं न बुद्धिः, मनो बुद्धि अहंकार चित्तानि नाहम् इति भगवत्पादैः प्रोक्तं। प्रथमे श्लोके एव उक्तं निर्वाण षट्के। तर्हि मनसा बन्धनानि स्वीकृतानि सन्ति, बुद्ध्या बन्धनानि स्वीकृतानि सन्ति। आत्मा मुक्तः अस्ति, तद्वदस्माकं वस्तुतः अस्माकं स्वभावः अपि मुक्तः, अस्माकं स्वरूपमपि मुक्तम्। एतादृशस्य मुक्तस्य स्वरूपस्य त्वया अनुभवः कर्तव्यः। कारणं ब्रह्मतत्त्वमपि मुक्तं, तद्वद् आत्मतत्त्वमपि मुक्तम्। श्रवणावसरे तु अस्माकं चेतसि भावः भवति यद् वास्तविकम् उच्यते। इदं कथनं तु सत्यं वर्तते, भगवत्पादानाम् एवं च एतस्य महानुभावस्य कथनं तु सत्यमस्ति, तादृश अनुभवोऽपि भवति। किन्तु यदा व्याख्यानं पूर्णं भवति, एतस्मिन् विषये चिन्तनं न भवति, अधिकं चिन्तनं न भवति चेत् पुनः साक्षात् व्याख्यानानन्तरं संसारस्य मायायाः आवरणम् आपतति, पुनश्च सर्वाण्यपि बन्धनानि अस्माभिः स्वीक्रियन्ते। तर्हि मुक्त्यै अयं देहः वर्तते, मुक्तेः अनुभवं कर्तुम् इदं शरीरं वर्तते इति कृत्वा भगवत्पादाः बहुभिः श्लोकैः इदमेव कथयन्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि, ब्रह्मतत्त्वमसि भावयात्मनि। कतिभिः श्लोकैः एतदुक्तं वा कति श्लोकैः एतत् प्रोक्तम्। एवं प्रकारेण अत्र पुनः अस्माकं यत् स्वरूपमस्ति तत् स्वरूपं ते निगदन्ति, कथयन्ति, प्रेरयन्ति, बोधयन्ति च। एवमेव पुनः अग्रे एकमेव सदनेक कारणं कारणान्तरनिरासकारणं कार्यकारणविलक्षणं स्वयं ब्रह्मतत्त्वमसि भावयात्मनि। अत्रापि कीदृशस्य ब्रह्मतत्त्वस्य निरूपणं,
तर्हि आदौ पदच्छेदः, तदनन्तरम् एतस्मिन् श्लोके ब्रह्मतत्त्वस्य अन्यानि कानि विशेषणानि अत्र प्रदत्तानि सन्ति तानि विलक्षणानि विशेषणानि अस्माभिः द्रष्टव्यानि सन्ति। एकम् एव सत् अनेक कारणं कारणान्तरं निरासकारणं कार्यकारणविलक्षणं स्वयं ब्रह्म तत् त्वम् असि भावय आत्मनि इति पदच्छेदः। एकस्य ब्रह्मणः एव सर्वत्र सत्ता अस्ति, एकमेव। उपनिषदः वचनं वर्तते, एकं सद्विप्रा बहुधा वदन्ति। इदम् एकं ब्रह्म तत्त्वम् अस्ति, किन्तु बहुधा वदन्ति, अर्थात् बहुभिः प्रकारैः एतस्य ब्रह्मतत्त्वस्य निरूपणम्। पुनश्च उपनिषदः वचनं वर्तते, एकोऽहं बहुस्यां प्रजायै, एकस्मात् बहुत्वं प्राप्नोति इदं ब्रह्मतत्त्वम्। एकाकी रमते बुधः, स एक एव अस्ति, तद् ब्रह्मतत्त्वम् एकमेव अस्ति। तर्हि एकं सद्विप्रा बहुधा वदन्ति। वस्तुतः ब्रह्मतत्त्वम् एकमेव अस्ति, किन्तु विविधानि रूपाणि धृत्वा सः समये समये आगच्छति। अर्थात् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहं, तदा आत्मानं सृजाम्यहं, परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय अहम स्वयं संभवामि युगे युगे, अर्थात समये समये, अर्थात क्षणे क्षणे। तर्हि परमात्मा स्वात्मानं सृजति। तद् ब्रह्मतत्त्वम् एकमेव अस्ति, एकः नारायणः, किन्तु विविधानि रूपाणि धृत्वा विविधैः अवतारैः सः अवतरति, आगच्छति। कदाचित् मत्स्यरूपेण, कदाचित् कूर्मरूपेण, कदाचित् वराहरूपेण, कदाचित् नृसिंहरूपेण, कदाचित् वामनरूपेण, एवं प्रकारेण बहुभिः रूपैः सः परमात्मा अवतरति। तद् ब्रह्मतत्त्वम् एव आगच्छति। तर्हि एतस्य श्लोकस्य प्रथमं वाक्यं, प्रथमः शब्दः अस्ति एकमेव। अद्भुता अस्माकं परम्परा वर्तते। यदा यदा अंकानां गणना भवति तदा तदा यदा एकम् इति संख्या आगच्छति चेत् एकं ब्रह्म एतदेव भवति। पश्चात् द्वैतवादः आगच्छति। सः ईश्वरः यदा एकस्मात् द्वित्वं प्राप्तवान् तदनन्तरं संख्या वृद्धिः जाता। एवं च तेन भगवता स्वयं एतद् कृतम्। एकोऽहं बहुस्यां प्रजाये, एकमेव अस्ति सर्वम्, एकं सद्विप्रा बहुधा वदन्ति। पश्चात् एकस्मात् विविधानि रूपाणि धृत्वा तद् ब्रह्मतत्त्वमेव आगच्छति। श्रीमद्भगवद्गीतायाः 10मोऽध्यायः पठ्यते चेत् ज्ञातुं शक्यते यद् एकस्मात् विविधानि रूपाणि धृत्वा सः कथम् आगतः। अश्वत्थः सर्ववृक्षाणाम् अक्षराणाम् अकारोऽस्मि, सामवेदोऽस्मि, वेदानां सामवेदोऽस्मि, मौनं चैवास्मि गुह्यानां, वादः प्रवदतामहम्। एवं प्रकारेण विविधानि रूपाणि धृत्वा सः आगतः। सरसामस्मि सागरः, एवं प्रकारेण विविधानि रूपाणि तेन धृतानि, किन्तु स एव परमात्मा यथा 10मे अध्याये विविधानि रूपाणि धृत्वा आगच्छति, स एव परमात्मा पुनः 11 अध्याये तानि सर्वाण्यपि रूपाणि स्वस्मिन्नेव पुनः स्थापयन्ति। एवं च सः कथयति, किम् इदानीम् अहम् एकः एव अस्मि, नान्यः पन्था विद्यते अयनाय, द्वितीयः मार्गः एव नास्ति। जगति अहम् अस्मि, मयि जगदस्ति इति द्विधा रूपं तेन दर्शितम्। इयं दृष्टिः अस्माकं विस्तृता भवेत्। तदर्थं भगवान् विभूतियोगं ददाति, एवं च विश्वरूपदर्शनं कारयति। एतयोः द्वयोः अध्याययोः इदमेव तात्पर्यं वर्तते, सर्वत्र अहमस्मि, मयि सर्वम् अस्ति।
इदं तात्पर्यं वर्तते। अस्माभिः दशमोऽध्यायः सम्यक् प्रकारेण अधीयते, पठ्यते, यत् सर्वत्र ईश्वरः अस्ति, अत्रापि ईश्वरः अत्रापि ईश्वरः, अर्थात् विभक्तरूपेण सर्वम् अवलोक्यते। किन्तु तत्सर्वम् एकीभूय एकस्मिन् स्थाने वर्तते, तस्य पुनः अनुभवः न क्रियते। अर्थात् दशमाध्यायस्य अनुभवः क्रियते, एकादशोऽध्यायः यं विषयं प्रतिपादयति तस्य विषयस्य अनुभवः न क्रियते। भगवान् कथयति न विविधानि रूपाणि धृत्वा आगच्छामि, पुनश्च तानि सर्वाण्यपि विविधानि रूपाणि मयि एव भवन्ति। यथा विविधाः नद्यः सन्ति, किन्तु तासां सर्वासामपि नदीनां विलीनीकरणं तु मयि समुद्रे एव भवति। तद्वत् तर्हि संसारेपि विविधाः जीवाः सन्ति, विविधाः योनयः सन्ति, किन्तु तासां सर्वासां योनिनां तेषां सर्वेषां जीवानाम् अन्ततो गत्वा एकस्मिन् स्थाने एव विलीनीकरणं भवति। अविलीनं विलीनं करोति इति विलीनीकरोति। तर्हि अत्र उक्तम् एकमेव, एकं सद्विप्रा बहुधा वदन्ति। ईश्वरः एकः अस्ति, ब्रह्मतत्त्वम् एकमस्ति। यदा नपुंसकलिङ्गे प्रयोगः क्रियते ब्रह्मतत्त्वस्य आत्मतत्त्वस्य चेत् एकं भवति, किन्तु यदा पुल्लिङ्गे प्रयोगः क्रियते परमात्मा ईश्वरः विभुः चेत् तत्र पुल्लिङ्गे एकः इति भवति। एकः विभुः किन्तु एकं ब्रह्म इति। वस्तुतः स्वरूपम् एकमेव अस्ति, किन्तु संस्कृतभाषायाः शब्दवैभवः अस्ति इति कृत्वा कुत्रचित् ब्रह्मेति, कुत्रचित् परमात्मेति, कुत्रचित् भगवान् इति शब्द्यते। कुत्रचित् नाम अत्र नपुंसकलिङ्गरूपेण प्रयोगः क्रियते चेत् अत्र पुल्लिङ्गरूपेण अपि प्रयोगः भवति। वस्तुतः एकमेव वर्तते तत्तत्त्वं। ब्रह्मेति परमात्मेति भगवान् इति शब्द्यते। तद्वत् एकमेव। पश्चादग्रे उक्तं सदनेक कारणम्। अत्र सत् शब्दस्य त्रयः अर्थाः भवन्ति। सत् शब्दस्य सत् अर्थात् किम्? ध्यानेन श्रोतव्यम्। ब्रह्मतत्त्वं कीदृशं तस्य परिचयः भगवत्पादैः अनुभवः कृतः अस्ति इति कृत्वा ते परिचयं प्रयच्छन्ति। तेषां परिचयः अर्थात् तैः ब्रह्मतत्त्वस्य यः परिचयः सम्प्राप्तः स एव परिचयः अस्माभिः सम्प्राप्तव्यः। महाजनो येन गतः स पन्थाः। तर्हि भगवत्पादाः कथयन्ति यद् एकमेव अस्ति ब्रह्मतत्त्वम्। द्वितीयं तस्य वैशिष्ट्यं किमस्ति? तर्हि उक्तं सत्। सत् शब्दस्य एकः अर्थः भवति सत्यं। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। तर्हि अत्र सत् अर्थात् सत्यं, शिवं, सुन्दरम्, एतत् सर्वं यत् प्रोक्तमस्ति तत् सत्। सत् शब्दस्य द्वितीयः अर्थः भवति सत्ता, अर्थात् तस्य ब्रह्मतत्त्वस्यैव सत्ता वर्तते सम्पूर्णेऽस्मिन् जगति। एतस्य ब्रह्माण्डस्य कश्चिदेकः चालयिता अस्ति। समग्रमपि इदं ब्रह्माण्डं कस्यचित् नियन्त्रणे वर्तते। कस्य नियन्त्रणे अस्ति? तर्हि ब्रह्मतत्त्वस्य। एकमेव, यत्र यस्य सत्ता अस्ति सा सत्ता अपि सत्या अस्ति। सत् शब्दस्य त्रयः अर्थाः, त्रयोऽपि अर्थाः महत्त्वपूर्णाः। सत् शब्दस्य तृतीयः अर्थः भवति अस्तित्वम्। अस्तित्वम्। यदा अस्माकं जगति उपस्थितिः वर्तते तदानीमपि तस्य अस्तित्वम् अस्ति। यदा वयं न आस्म तदानीमपि तस्यैव उपस्थितिः आसीत्, तस्यैव सत्ता आसीत्, तस्यैव अस्तित्वम् आसीत्। यदा वयं न भविष्यामः तस्मिन् समयेपि तस्यैव सत्ता भविष्यति, तस्यैव अस्तित्वं भविष्यति, तदेव सत्यं भविष्यति। अतः सर्वेषु कालेषु कारणं कारणानामपि कारणं तद्वदत्र प्रोक्तं यत् सत् अर्थात् सत्यं, ज्ञानं,
अनन्तं ब्रह्म इति उक्तं वर्तते। उपनिषदः वचनमस्ति, सत्यं ज्ञानम् अनन्तं ब्रह्म। तद्वत् अस्तित्वं, तृतीयार्थः कृतः अस्तित्वं। यद् ईश्वरस्य अस्तित्वमस्ति सदा सर्वदा सर्वत्र, तस्यैव अस्तित्वं वर्तते। अत्र अस्तित्वम् इत्यत्र अस्ति शब्दः महत्वपूर्णः अस्ति। अस्ति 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 इति अस्माभिः दृढतया स्वीक्रियते, तदानीं तद् अस्तित्वं भवति। यथा मानवे मानवत्वं, धर्मे धर्मत्वं, ग्रन्थे ग्रन्थत्वं, व्याख्याने व्याख्यानत्वं, तद्वद् अस्तित्वम्। अत्र त्वम् असि एतादृशः भावः नास्ति। ईश्वरः अस्ति, एवं च तस्य अस्तित्वं यदि उद्घाटितलोचनाभ्यां नेत्रपूर्ण ज्ञानपूर्ण दृष्ट्या यदि अस्माभिः अवलोक्यते चेत् सर्वेषु स्थानेषु तस्य अस्तित्वं प्रतीयते। समुद्रं पश्यामः चेदपि तस्य अस्तित्वम् अनुभूयते। न केवलं मन्दिरं गत्वा ईश्वरस्य अनुभवः भवति, तत्रैव ईश्वरस्य अस्तित्वमस्ति इति न, सर्वत्र अस्ति। एका पिपीलिका गच्छति, एकः मशकः उड्डयति, तत्सर्वम् अस्माभिः बहु ध्यानपूर्वकम् एकाग्रचेतसा यदि सर्वम् अवलोक्यते चेत् ज्ञातुं शक्यते यद् ईश्वरस्य अस्तित्वं तु अस्ति, तस्य अस्तित्वमस्ति। सर्वत्र तस्य उपस्थितिः वर्तते। उपस्थितिं द्योतयति, प्रकाशयति। यथा मशकः उड्डयति चेत् तस्यापि एकः ध्वनिः भवति। कीदृशः? रवः, गणगणायमानः मशकः। तद्वत् समुद्रस्यापि तरङ्गाः सन्ति, एवं च समुद्रस्यापि एकः ध्वनिः, नद्याः अपि एकः ध्वनिः, कोकिलः वदति तस्यापि एकः ध्वनिः, भ्रमरः मधुरं गुञ्जनं करोति चेत् तस्यापि एकः ध्वनिः। एवं प्रकारेण सर्वत्र केनचित् प्रकारेण स्वकीयाम् उपस्थितिं दर्शयति, तस्य अस्तित्वं द्योतयति, प्रकाशयति। एवं च अस्माभिः स्वीकर्तव्यः भवति सः ध्वनिः, एवं च स्वीकर्तव्यं भवति तस्य अस्तित्वम्। अस्तित्वम् ईश्वरस्य सत्ता अस्ति, तस्य अनुभवः। यदा वसंत ऋतुः आगच्छति, वनं गत्वा अस्माभिः वृक्षाणाम् अवलोकनं क्रियते चेत् ज्ञातुं शक्यते, ओ कः अत्र रङ्गान् पूरयति, कीदृशम् अद्भुतं वातावरणं। विविधाः वृक्षाः, एकस्मिन् वृक्षे बहूनि पर्णानि भवन्ति, किन्तु तथापि द्वयोः पर्णयोः समानता न भवति, वैलक्षण्यं तत्र दर्शितं। तत् किं द्योतयति, किं प्रकाशयति, किं सूचयति? तस्य अस्तित्वमस्ति इति। विविधानि पुष्पाणि सन्ति, पुष्पाणि दृष्ट्वा अस्माभिः अनुभवः कर्तव्यः। ईश्वरस्य अस्तित्वमस्ति, नान्यथा एतादृशं कर्तुम् अन्यः कः समर्थः? स एव समर्थः, स एव सर्वं कर्तुं शक्नोति। कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः अस्ति। अत्र एतस्मिन् वाक्येपि अन्यथा कर्तुं समर्थः, तद् महत्वपूर्णमस्ति। यदि सः विचारयति, यदि सः इच्छति, सः नाम ईश्वरः। यदि सः ईश्वरः इच्छति, यदि सः ईश्वरः विचारयति चेत् सः स्तम्भात् अपि प्रकटितः भवति नृसिंहरूपेण। यदि सः विचारयति मया मत्स्यरूपेण गत्वा कार्यं कर्तव्यमस्ति चेत् मत्स्यरूपेण अपि कार्यं कर्तुं शक्नोति। कूर्मरूपेण आगच्छति, मन्द्राचलं धृत्वा समुद्रमन्थनं कारयति, एवं च अमृतं यस्मै वा येभ्यः अमृतं देयमस्ति तस्मै तेभ्यः अमृतं ददाति। कीदृशी स्थिति, कीदृशी सत्ता। एतत् सर्वं श्रुत्वा श्रुत्वा पठित्वा पठित्वा विचिन्त्य विचिन्त्य अस्माभिः ईश्वरस्य यद् अस्तित्वमस्ति तस्य स्वीकारः कर्तव्यः वर्तते। इदमेव तात्पर्यं वर्तते अत्र। एतदेव प्रयोजनम् एतस्य। अतः एतत् स्वीकर्तव्यं यत् सत् अर्थात् सत्यं, सत् अर्थात् तस्य सत्ता, सत् अर्थात् तस्य अस्तित्वं। त्रयमप्यस्ति। सदा सर्वदा ब्रह्मतत्त्वं सत्यमस्ति, सदा सर्वदा ब्रह्मतत्त्वस्य सत्ता अस्ति, सदा सर्वदा ब्रह्मतत्त्वस्य अस्तित्वमस्ति। भवतु तद् ब्रह्मतत्त्वम् एकमेव अस्ति, एकमस्ति अतः सत्यम्, एकमस्ति अतः तस्य सत्ता, सत्ता एकस्यैव भवति। गृहेपि अस्माभिः अवलोक्यते यत् कस्यचित् एकस्य सत्ता भवति,
यदा बहूनां सत्ता भवति चेत् कोलाहलः भवति, कलहः भवति, किन्तु एकस्यैव सत्ता पूरा काले कुटुम्बव्यवस्था तादृशी आसीत् यत् संयुक्तपरिवारेपि यदि सर्वेपि जीवन्ति स्म चेत् तस्मिन् समयेपि सत्ता तु एकस्यैव भवति। सः वदति, सः कथयति, वेदाज्ञा राजाज्ञा, पश्चात् तत्र अन्यः विचारः न कर्तव्यः। तर्हि कुटुम्बपरिवारे यथा एकस्य सत्ता चलति, एकस्य आज्ञा चलति चेत् एतस्मिन् सम्पूर्णे ब्रह्माण्डे अपि कस्यचित् एकस्यैव सत्ता अस्ति, कस्यचित् एकस्यैव आज्ञा वर्तते। एवं च तस्य अस्तित्वम् अस्ति इति कृत्वा एतद् वर्तते। अनेकं कारणम्, अनेकानां कारणम्, अनेककारणम्। यस्य यस्य तत्त्वस्य यथा पृथ्वी तत्त्वमस्ति, जलतत्त्वमस्ति, वायुतत्त्वमस्ति, तेजतत्त्वमस्ति, आकाशतत्त्वमस्ति, तर्हि अत्र उक्तं सर्वस्यापि तत्त्वस्य एकमेव कारणम्, इदमेव कारणम्, अनेकानाम् एकं कारणम्। परमात्मा यस्य सर्जनं करोति तस्य सर्जनस्य कारणं स एव परमात्मा अस्ति, अर्थात् एकं कारणम्। एवं प्रकारेण उक्तं कारणान्तरं द्वितीयं कारणं। तर्हि विविधानि कारणानि यथा भवन्ति, निमित्तकारणमपि भवति, उपादानकारणमपि भवति। तर्हि अत्र परमात्मा उपादानकारणरूपेणापि वर्तते, निमित्तकारणरूपेणापि वर्तते। एवं च यदा अस्तित्वस्य विचारः कर्तव्यः भवति, ईश्वरस्य अस्तित्वस्य विचारः कर्तव्यः वर्तते चेत् तस्मिन् समये शास्त्रेषु किमुक्तम्? अभिन्ननिमित्तोपादानकारणम्। एकं निमित्तं कारणं भवति, एतस्मिन् विषये अस्माभिः पूर्वं चर्चा कृता वर्तते, अतः पुनः तां चर्चाम् अत्र अहं न करोमि। किन्तु एकं निमित्तकारणं भवति, तद्वद् एकम् उपादानकारणं भवति। किन्तु एतस्य जगतः स्रष्टा एकः परमात्मा अस्ति, स एव परमात्मा निमित्तकारणमप्यस्ति, उपादानकारणमप्यस्ति। किन्तु कीदृशं निमित्तकारणं, कीदृशम् उपादानकारणं? तर्हि उक्तम् अभिन्ननिमित्तोपादानकारणं। तत्रापि भेदः नास्ति, भिन्नता नास्ति, अभिन्नत्वम् एकं कारणम्। पश्चादग्रे पुनः कथयति निरासकारणं। यथा परमात्मा सर्वं सृजति चेत् सर्जनस्य कारणम् एकः परमात्मा अस्ति, तद्वद् विसर्जनस्यापि कारणं परमात्मा अस्ति। स एव सर्वं सृजति, स एव सर्वं पाति, स एव सर्वं नश्यति, नाशयति, नष्टं करोति। अर्थात् उत्पत्ति स्थिति लय कारणरूप स एव परमात्मा। पुनश्च सच्चिदानन्दरूपाय विश्वोत्पत्त्यादि हेतवे, समग्रस्य विश्वस्य उत्पत्ति विषये, स्थिति विषये, लय विषये स ईश्वरः एव कारणभूतः वर्तते। तं श्रीकृष्णं वयं नुमः, श्रीकृष्णाय वयं नुमः, तस्मै श्रीकृष्णाय वयं नुमः, एतादृशाय श्रीकृष्णाय वयं नुमः। एवं प्रकारेण अत्र प्रोक्तं यत् निरासकारणं कार्यकारणविलक्षणं। पुनश्च अत्र उक्तं कार्यात् कारणाच्च विलक्षणमिदं तत्त्वं। पुनश्च कार्येपि ब्रह्मणः पूर्णतया समावेशः कर्तव्यः इति न, कारणे अपि समावेशः कर्तव्यः एतदपि न, किन्तु अत्रैव तस्य समाधानं भवति। अर्थात् कार्यमपि न, कारणमपि न, कार्यकारणाभ्यां विलक्षणः ईश्वरः, कार्यकारणाभ्यां विलक्षणं ब्रह्मतत्त्वम्। एतादृशस्य ब्रह्मतत्त्वस्य अस्माभिः चेतसि ध्यानं धर्तव्यमस्ति, अनुभवः कर्तव्यः अस्ति। अस्तु, अत्र कालः अस्माभिः द्रष्टव्यः भवति इति कृत्वा द्वाभ्यां श्लोकाभ्यां सत्रस्य परिसमाप्तिः। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।